जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः।
कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं
मुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं। लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं। लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं। लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं। लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं। लङ्कापुर्यां
प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं
स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं
सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनामवन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनामवन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनामवन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनामवन्दनं वन्दान्यं राम्यकार्यस्थितदक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं
भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं
भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थित दक्षमण्यमः। कामरूपं महादेव नित्यं सर्वरोगापः मञ्जजनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वभघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं
राम्यकार्यस्थितः दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितः दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितः दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितः दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितः दक्षमण्यमः कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि मनोजवं मारुततुल्यवेगं
जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः। कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वावघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः। कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वावघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः। कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वावघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः। कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनास्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्टं सेतुबन्धे चोत्तमं बलीयामः। सुग्रीवसख्यं कपिराज सेव्यमः सर्वावघं भक्तहरं नमामि। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनासुनं महाबलन्तं स्वर्णकायं पिङ्गलाक्षमूर्तिं सिंहनादं यः करे दिगन्तं भक्तानुकम्पिं हनुमन्तमीढे। रामनाम वन्दनं वन्दान्यं राम्यकार्यस्थितं दक्षमण्यमः।
कामरूपं महादेवनित्यं सर्वरोगापहमञ्जनस्यं लङ्कापुर्यां प्रज्वलन्तं प्रहष्ठं सेतुबन्धे चोत्तमं बलीयामः सुग्रीवसख्यं कपिराज सेव्यमः सर्वभगं भक्तहरं नमामि।